ഓം ശ്രീ ഗുരുഭ്യോ നമഃ. ഓം നമോ നാരായണായ. ഓം നമോ ഭഗവതേ വാസുദേവായ. ഓം കവികുലഗുരുഃ കാളിദാസഃ. ഓം ശ്രീ ഗുരുഭ്യോ നമഃ. കാളിദാസസ്യ കൃതയഃ. കാളിദാസഃ त्रीणि रूपकाणि रचितवान्. तानि माळविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं च भवन्ति. ऋतुसंहारः, मेघसन्देशः इति खण्डकाव्ये, कुमारसम्भवं, रघुवंशः चेति द्वे महाकाव्ये च सन्ति. माळविकाग्निमित्रम्. माळविकाग्निमित्रे नाटके 5 अङ्गाः सन्ति. अस्मिन् नायकः अग्निमित्रः भवति. सः धीरललितः. नायिका तु माळविका च. नायकस्सु शृङ्गवंश्यः नृपः, माळविका विदर्भराजकन्या इति वृत्तम् ऐतिहासिकम्. कालिदासस्य प्रथमं नाटकमिति प्रसिद्धिः. विदर्भराजः यज्ञसेनः माळवराजं माधवसेनं प्रति शत्रुत्वेन अवर्तत. समीपस्थस्य देशस्य विदिशायाः राजा आसीत् अग्निमित्रः. अग्निमित्रेण साकं बन्धं स्थाप्य स्वसोदरीं माळविकाम् अग्निमित्राय पाणिग्रहणं कर्तुं माधवसेनः निश्चिकाय उचितः सन्नाहः च कृतः. तदर्थं माधवसेनः माळविकया सह विदिशां प्रति प्रस्थितः. किन्तु मार्गमध्ये यज्ञसेनस्य सैन्यं तान् आक्रम्य माधवसेनं बबन्ध. किन्तु माळविका सख्या सह रक्षां प्राप. किन्तु पुनरपि चौरेराक्रान्ता ते परस्परं वियुक्ताः. अन्ते माळविका अग्निमित्रस्य भार्यायाः धारणीदेव्याः सकाशं प्राप. लावण्यवतीं माळविकां धरणी नृत्यपठनाय गुरोः सकाशं प्रेषितवती. राज्ञः दृष्टिपथात् तां निवारयितुं धरणीदेवी अयतत. तथापि नृत्यवेदिकायाम् आगतां तां दृष्ट्वा नायकः अग्निमित्रः तस्याम् उत्सुकमना बभूव. विदूषकस्य सहायेन नायिका नायकयोरन्ते परिणयः सञ्जातः. नाटकमिदम् अनन्तरवर्तिनां श्रीहर्षादीनामपि उपजीव्यं भवति. वैदर्भीरीतिरेव कविनात्र उपयुक्ता. प्रसादगुणः अधिकतया दृश्यते. आचार्ययोः गणदासचारुदत्तयोः विवादप्रसङ्गः नाटकीयतां जनयति. ओम श्री गुरुभ्यो नमः. ओम नमो नारायणाय. ओम नमो भगवते वासुदेवाय. ओम सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु. ओम शान्ति शान्ति शान्तिः. अक्षरं यल्परिभ्रष्टं मात्राहीनं जये भवेत् तत्सर्वं क्षम्यतां देव. रक्ष रक्ष जनार्दन. Please subscribe to my channel. Press the bell icon for notifications. And please share my channel videos. Thank you very much.